हरिः ओम्। ॐ श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतम्। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणः धर्म भवतः परमो मतः किंजपन्युच्यते जन्तु जन्म संसार बन्धनात्। श्री भीष्म उवाच जगत प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन्तु वन्यमस्यश्च जजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाख्यं स्तवेरच्चे नरः सदा। परमं जो महत्तेजः परमं जो महत्तपः परमं जो महद्ब्रह्म परमं जो परायणं पवित्राणं पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां जो व्यापिताम्। यथा सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत् बुद्भाव भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगो विदं नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमन् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्तानो भृतादिनिधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराख्यो महाशनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्वष्टास्तविष्ठस्तविरो ध्रुवाः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभृतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वर विक्रमी धन्वी मेधावी विक्रमः क्रमम् अनुत्तमो दुराधर्ष कृतज्ञो कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहसंवश्चरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघ पुण्डरीकाख्यो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वज्योनि शुचिस्रवाः अमृतः शाश्वतस्ताणुर्वरारोह महातपाः सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेद वेद विदव्यंगो वेदांगो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्विंह चतुर्दष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भक्ता सहिष्णुर्जगदादिजः अनोघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघ शुचिरुज्जिताः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोच्चाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्ति महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महादिदुक् महेश्वासो महैर्भर्ता श्रीनिवासः शताङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः
अमृत्यु सर्वदृक्सिंह संधाता संधिमान स्थिरः अजो दुर्मर्षण शस्ता विश्रुतात्मा सुरारिः गुरुरुगुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रगवी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृतात्मा संवृत संप्रमर्दनः असंवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधुर्जनोर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाहि वृषो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः शुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूप बृहद्रूप शिविविष्ट प्रकाशनः ओजोस्त्यजो द्युतिधर प्रकाशात्मा प्रतापनः रुद्ध स्पष्टाक्षरो मंत्रश्चंद्रांशु भास्कर द्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्य व्यक्तरूपश्च सहस्रजिदनन्तजिते इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधोहा क्रोधकृत्कर्ता विश्वबाहुर्महीर्धरः अच्युतः प्रथितः प्राण प्राणदो वासवानुजः अपङ्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्जो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकोस्तारणस्तारः सुरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महद्धिरुद्धो वृद्धात्मा महाख्यो गरुडध्वजः अतुल शरभो भीम समजज्ञो वीरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवख्यो मनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहाः व्यवसाय व्यवस्थान संस्थान स्थान दुध्रुवः परद्धि परम स्पष्टस्तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः विरह शक्तिमतं श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राण प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शनः काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्राम विश्वदक्षिणः विस्तारस्तावरस्ताणु प्रमाणं बीजमभ्यम् अर्थोनर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तभिष्टर्भुर्धर्मजूपो महामखः नक्षत्रनिमि नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेजश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रता सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरजितक्रोधो वीरबाहुर्विदारणः श्वापनः शवशो व्यापी नैकात्मा नैककर्मकृत् वश्चरो वश्चलो वष्टिरत्नगर्भो धनेश्वरः धर्मगुप्धर्मी सत्सत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमि सत्तस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमोपमृतभः सोमो पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्ह सत्त्वताङ्पतिः जीवो विनयिता साक्षी मुकुन्दो मित विक्रमः अम्बो निधिरनन्तात्मा महोदधिशयन्तकः अजो महार्य स्वभाव्योजित मित्र प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनी पतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः
वेधा स्वांगोचितः कृष्णो दृढ़ संकर्षणच्युतः वरुणो वारुणो वृक्ष पुष्कराख्यो महामनाः भगवान् भगानन्दी वनमालिहलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः शुद्धन्वाखण्ड परशुर्दारुणो द्रविण प्रदाः दिविस्तृक् सद्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामा सामगः साम निर्बाणं भेषजं भिषक् संन्यास कृच्छमो शान्तो निष्ठा शान्तिपरायणम् शुभांग संतिद स्रष्टा कुमुदः कुवलेशयः गुहितो गोपतिर्गोप्ता वृषभाख्यो वृषप्रियः अनिर्वर्ति निवृतात्मा संक्षिप्त खेम कृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमतांबरः श्रीदा श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकोत्रयाश्रयः स्वक्ष शृंग शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वतश्चक्षुरनिश शाश्वत स्थिरः भूषय भूषण भूति वृषोको शोकनाशनः अर्चिस्मान् अर्चित कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नमित विक्रमः कालनेमिनिः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः निर्देश्य वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्य ब्रह्मकुद ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतु महाजज्ञा महाजज्ञो महाहवीं स्तभ्यस्तव प्रियः स्तोत्रं स्तुति स्तोतारण प्रियः पूर्णपुरैता पुण्य पुण्यकीर्तिरनामयः मनजवस्थितकरो वसुरता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहवीः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेन चतुश्रेष्ठ सन्निवास सुजामूनः भूतावासो वासुदेवः सर्वसुनलयो नलः दर्पः दर्पदो द्रुप्तो दुर्धरथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्ति शताननः एकनैकः सबः किंजत् पदमनुत्तमम् लोकबन्धु लोकनाथ माधवो भक्तवत्सलः सुवर्ण वर्णो हेमांगो वरांगश्चंदनांगदी विरहा विषम शून्य घृता शिरचलश्चलः अमानि मानदो मान्यो लोको स्वामी त्रिलोक ध्रुक् सुमेधा मेधजो धन्य सत्य मेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारीहं शुभांगो लोको सारंगः सुतंतु तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदरो रत्ननाभो सुलोचनः अर्कोबाजसन श्रृंगी जयंत सर्वविजयी सुवर्ण बिंदुरक्षभ्य सर्वभागीश्वरेश्वरः महारदो महागर्तो महाधूतो महानिधि कुमुदः कुंदरः कुंदः पर्जन्नः पावनो नीलः अमृतासोमृत वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित् शत्रुतापनः नैग्रोधो दुम्ब सत्यश्चाणुरंध्र निषूदनः सहस्रार्ची सप्तजीव सप्तदा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद् भयनाशनः अणुर्बृहत् कृशोस्तूलो गुणभूर्निर्गुणो महान् अद्भुत स्वद्भुत श्वास प्राग्वंशो वंशवर्धनः भारभुक्थितो योगी योगी स सर्वकामदः आश्रमो श्रमणः क्षाम सुवर्णो वायुवाहनः धनुर्धर धनुर्वेदो दंडो दमयितादमः अपराजित सर्वशो नियंता नियमो यमः सत्यवान् सात्विक सत्य सत्य धर्म परायणः अभिप्रायः प्रियार्होः प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचि हृद्भुग्विभुः रविर्विरोचनः सूर्य सवितारविलोचनः अनंतो हुतभुद्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिल कपिरप्यः
स्वस्ति द स्वस्ति कुत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणहम् औरद्र कुंडली चक्री विक्रम रुचित शासनहम् शब्दतिग् शब्दसः शिशिरः सर्वरीकरहम् अक्रूरोपेशलो दक्षो दक्षिणः क्षमिणांबरः विद्वतमो वितभय पुण्य श्रवण कीर्तनहम् उत्तारण दुष्कृतिः पुण्य दुस्वप्ननाशनः विरहारक्षण संतो जीवन पर्यवस्थितहम् अनंत रूप अनंत सृजित मन्यु भयापह चतुरश्लोक वीरात्मा विदिशो व्यादिशो दिशाहम् अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जन जन्मादि भीमो भीम पराक्रमः आधारो निलयो दाता पुष्पहास प्रजागरः ऊर्ध्वः सत्पथाचारः प्राणदः प्रणवः पणाहम् प्रमाणं प्राणनिलयः प्राणभूत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगहम् भूर्भुवः स्वरुत्तार सविता प्रपितामहम् यज्ञो यज्ञ जगपति यज्ञ यज्ञो यज्ञवाहनम् यज्ञमृज्यज्ञ कुरुज्यज्ञ यज्ञ भुग्यज्ञ साधनः यज्ञान्तकृज्यज्ञ गुह्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकीनन्दनः षष्ठाक्षिति स पापनाशनः शङ्खभ्रूर्नन्दकी चक्री सर्गध्वन्वगदाधरः रथाङ्गपाणिरक्षभ्य सर्वप्रहरणायुधं सर्वप्रहरणायुध ॐ नमः इति सर्वप्रहरणायुध ॐ नमः इति दं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनामशेषेण प्रकीर्तितं य इदं शृणुया नित्यजश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोमृत्रेह च मानवः वेदान्तको ब्राह्मणः सत् क्षत्रियो विजयी भवेत् वैश्योधन समृद्धः सत् शूद्र सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात् कामान् प्राप्नुयात् कामी प्रजार्थे प्राप्नुयात् प्रजां भक्तिमान् च सदुत्थाय शुचिस्तद्गतमानस सहस्रं वासुदेवस्य नाम्ना मे तत्प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयं प्राप्तो तनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगद्युतिमान् बलरूप गुणान्वितः रोगार्थमुच्येत रोगात् बद्धो मुच्येत बन्धनात् भयन्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्तो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं तव मधीयानः श्रद्धा भक्ति समन्वितः जुज्येतात्म सुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च माश्चर्य न जो न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौश्च चन्द्रक नक्षत्राखं दिशोर्भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः चसुरासुरगन्धर्वं सचक्षुरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिसत्त्वं तेजोबलं धृतिः वासुदेवात्मका नाहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयो पितरो देवा महाभूतानि धातवः जंगमं जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेत् सर्वजनार्दनात् एक विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्याम् इमं तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठ्येद्य इच्छेद पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्यम् भजन्ति जे पुष्कराख्यं न ते जानति पराभवं न ते जानति पराभवं न ते जानति पराभवम् ओम तस्सदिति श्री महाभारते शतसहस्रां संहितायां वयासिक्यमानुशासनिके पर्वणि भीष्म युधिष्ठिर संवादे श्री विष्णु दिव्य सहस्रनाम स्तोत्रम हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्।